Mysore V Amba Prasad Music Presents. अथ द्वितीयोऽध्यायः सांख्ययोगः संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णा कुलेक्षणम् विषीदन्तम् इदं वाक्यम् उवाच मधुसूदनः तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः तं तथा कृपयाविष्टमश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यमुवाच मधुसूदनः तं तथा कृपयाविष्टमश्रुपूर्णाकुलेक्षणम् विषीदन्तमिदं वाक्यमुवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वा कश्मलमिदम् कश्मलमिदं विषमे समुपस्थितं अनार्यजुष्टम् अस्वर्ग्यम् अकीर्तिकरमर्जुन कुतस्त्वा कश्मलमिदं
कुतस्त्वाकश्मलमिदम् कुतस्त्वाकश्मलमिदम् विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् श्रीभगवानुवाच कुतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यमकीर्तिकरमर्जुन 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 क्लैब्यं मा स्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदयदौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप क्लैब्यं मास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदयदौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप क्लैब्यं मास्मगमः पार्थ नैतत्त्वय्युपपद्यते क्षुद्रं हृदयदौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप क्लैब्यं मास्मगमः
प्रार्थनैतत्त्वैरुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप क्लैब्यं मास्मगमः प्रार्थनैतत्त्वैरुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप क्लैब्यं मास्मगमः प्रार्थनैतत्त्वैरुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप अर्जुन उवाच कथं भीष्ममहं संख्ये कथं भीष्ममहं संख्ये द्रोणञ्च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणञ्च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणञ्च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणञ्च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणञ्च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन अर्जुन उवाच गुरुनहत्वाहि महानुभावान् श्रेयो भोक्तुम् भैक्ष्यमपीह
भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरुनिहैव भुञ्जीयभोगान् रुधिरप्रदिग्धान् गुरुनहत्वाहि महानुभावान् श्रेयो भोक्तुम् भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरुनिहैव भुञ्जीयभोगान् रुधिरप्रदिग्धान् गुरुनहत्वाहि महानुभावान् श्रेयो भोक्तुम् भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरुनिहैव भुञ्जीयभोगान् रुधिरप्रदिग्धान् गुरुनहत्वाहि महानुभावान् श्रेयो भोक्तुम् भैक्ष्यमपीह लोके गुरुनहत्वाहि महानुभावान् श्रेयो भोक्तुम् भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरुनिहैव भुञ्जीयभोगान् रुधिरप्रदिग्धान् गुरुनहत्वाहि महानुभावान् श्रेयो भोक्तुम् भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरुनिहैव भुञ्जीयभोगान् रुधिरप्रदिग्धान् गुरुनहत्वाहि महानुभावान् श्रेयो भोक्तुम् भैक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरुनिहैव भुञ्जीयभोगान् रुधिरप्रदिग्धान्
गुरुना हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपि हलोके हत्वार्थ कामांस्तु गुरुनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विद्मः न चैतद्विद्मः न चैतद्विद्मः कतरन्नो गरीयो कतरन्नो गरीयो कतरन्नो गरीयो यद्वा जयेम यद्वा जयेम यदि वानो जयेयुः यदि वानो जयेयुः यदि वानो जयेयुः याने वहत्वा याने वहत्वा याने वहत्वा न जिजीविषामः न जिजीविषामः न जिजीविषामः तेवस्थिताः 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 प्रमुखे धार्तराष्ट्राः प्रमुखे धार्तराष्ट्राः प्रमुखे धार्तराष्ट्राः न चैतद्विद्मः कतरन्नो गरीयो न चैतद्विद्मः कतरन्नो गरीयो न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वानो जयेयुः यद्वा जयेम यदि वानो जयेयुः यद्वा जयेम यदि वानो जयेयुः याने वहत्वा न जिजीविषामः याने वहत्वा न जिजीविषामः याने वहत्वा न जिजीविषामः तेवस्थिताः प्रमुखे धार्तराष्ट्राः तेवस्थिताः प्रमुखे धार्तराष्ट्राः तेवस्थिताः प्रमुखे धार्तराष्ट्राः न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वानो जयेयुः न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वानो जयेयुः न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वानो जयेयुः याने वहत्वा न जिजीविषामः तेवस्थिताः प्रमुखे धार्तराष्ट्राः याने वहत्वा न जिजीविषामः तेवस्थिताः प्रमुखे धार्तराष्ट्राः याने वहत्वा न जिजीविषामः तेवस्थिताः प्रमुखे धार्तराष्ट्राः न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वानो जयेयुः याने वहत्वा न जिजीविषामस्तेवस्थिताः प्रमुखे धार्तराष्ट्राः न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वानो जयेयुः याने वहत्वा न जिजीविषामस्तेवस्थिताः प्रमुखे धार्तराष्ट्राः न चैतद्विद्मः कतरन्नो गरीयो यद्वा जयेम यदि वानो जयेयुः याने वहत्वा न जिजीविषामस्तेवस्थिताः प्रमुखे धार्तराष्ट्राः।
कार्पण्यदोषोपहतस्वभावः कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वाम् धर्मसम्मूढचेताः यच्छ्रेयस्यात् निश्चितं ब्रूहि तन्मे शिष्यस्तेहम् साधिमाम् त्वाम् प्रपन्नम् कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वाम् धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेहं साधिमां त्वां प्रपन्नम् कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वाम् धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेहं साधिमां त्वां प्रपन्नम् कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वाम् धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेहं साधिमां त्वां प्रपन्नम् कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वाम् धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेहं साधिमां त्वां प्रपन्नम् कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वाम् धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेहं साधिमां त्वां प्रपन्नम् To watch more videos from our YouTube channel, please click on the links given in the description box below.